दीपं आचमनीयं सुधाय नमः। ओम शरणागतदीनार्थ परित्राण परायणि सर्वस्यार्ति हरिदेव नारायण नमस्ते। मंत्रहीनं क्रियाहीनं भक्तिहीनं दुरेश्वर अद्वचितं मया देव परिपूर्णं दास्मि। गणपत्यादि पंचदेवताभ्यो दुर्वावदर्घतपुष्पाणं निवेदयामि समर्पयामि। आयुर्देहि जसो देहि श्रियं देहि त्वमेव च पुत्रं पौत्रं पौत्रं च देहि मे गणनाग गणपत्यादि पंचामृत स्नापयामि। वरुणाय पंचामृत स्नापयामि। आदित्यादि नवग्रहेभ्य पंचामृत स्नापयामि। इंद्रादि दशदिक्पालेभ्यो पंचामृत स्नापयामि स्नापयामि। नैवेद्यं षोडशभेदं भक्तं भज्यं समन्वितं नानाभीतं परमिदं मे प्रियतामे सनार्दनं। गणपत्यादि नैवेद्यं स्वाहा प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहाय नैवेद्यमुद्रां दधे चण्डविद्यन्ते आचमनीयं सुधाय नमः। अलसस्य मुखे रुद्र कंठे विष्णुवकर्दिता आदौ शैव सित ब्रह्मा मध्ये माधुगुणादिता उगे च सागरा सप्त अवदिवास्वमेदिनी उदरे सर्वतीर्थानि चिन्तयितं प्रभुजे घटपति देवताभ्यो साङ्ग सिंह शिरोहर भवः। ओम भस्वारत्नारञ्जित चारुकेशो भस्वञ्ज दिव्यतेना प्रभाति विश्वाकाशवकाश गणपति शिखरे भाति जस्योदयादरो सर्वानन्दा प्रदाता हर हर नमिदं पातुवं विश्वोचको सबाकुशिम शङ्कासं कश्यपेवादोतिं धन्तारि सर्वपापघ्नं प्रणतस्मिन् दिवाकरः। सूर्यनारायणाय नमः। सूर्यनारायणाय वाहुयामि। सूर्यनारायणाय तनागच्छ नमः। सूर्यनारायणाय आसनं निवेदयामि। सूर्यनारायणाय पादासन निवेदयामि। सूर्यनारायणाय पद्यार्घ्यं निवेदयामि। सूर्यनारायणाय पंचामृतं स्नापयामि स्नापया। सूर्यनारायणाय अभयचरणारविन्दजुगले सचन्दनकुसुमाञ्जलिं निवेदयामि समर्पयामि। नमो ब्रह्मण्यदेवाय गोब्रह्महिताय च जगदीताय कृष्णाय गोविन्दाय नमो नमः। ओम सभाकुसुमसङ्गासङ्गस्य माधो सिंहन्तारि सर्वपापघ्नं प्रणतस्मिन् दिवाकर। सूर्यनारायणाय नैवेद्यं प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा अमानाय स्वाहा नैवेद्यमुद्रां दर्शय चण्डनविद्यं ते आचमनीयं सुधाय नमः। शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्ति हरिदेव पंचदेवताभ्यः स्वाहा। इदं गणेशाय। शन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्यानगम्यं वन्दे विष्णुभावहरं सर्वलोकैकनाथं महालक्ष्मीनारायणाय पुष्पाञ्जलिं निवेदयामि समर्पयामि। ॐ श्रीश्च लक्ष्मीश्च पत्न्या होरात्रे पक्षणत्राणि रमसन्नव्यातमितनिशानाः उमैशान सर्वलोकैशान स्वाहा। इदं महालक्ष्मीनारायणाय स्वाहा। इदं महालक्ष्मीनारायणाय स्वाहा। इदं महालक्ष्मीनारायणाय स्वाहा। इदं महालक्ष्मीः नारायणाय। ओम सासन्दन्दुसारहारधवणा जासुब्राभ्रस्ताभूता जावीणावरदण्डमण्डितकरा जासेत पद्मासनाः। ओम पावकान सरस्वती स्वाहा। इदं सरस्वती मातृभ्यैः स्वाहा। इदं सरस्वती मातृभ्यैः स्वाहा। इदं सरस्वती मातृभ्यैः स्वाहा। इदं सरस्वती महादेव्यैः। वन्दे शम्भो मापतीश्वरगुरु वन्दे जगत्कारणं वन्दे वनसमुग्धधरं वन्दे वसुनम्पति वन्दे सूर्यससङ्गवर्णेनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ओम त्रय ओम नमः शिवाय धवलेश्वर नमः शिवाय अष्टेश्वर नमः शिवाय सप्तेश्वर नमः शिवाय मुक्तेश्वर नमः शिवाय चंद्रशेखर। मझिरे ତ କୁଆଡ଼େ ଦଉଛି ଆଉ ଟିକେ ରହ, ଆଉ ଟିକେ ଆଉ ଟିକେ। ओम पूर्णाय स्वाहा। पूर्णाय सूर्य नारायण चंद्र महाग्रह भौम महाग्रह बुद्ध महाग्रह बृहस्पति महाग्रह शुक्र महाग्रह शनिश्चर महाग्रह राहु महाग्रह केतु महाग्रह आवाहयामि ओम देव लक्ष्मी नारायणाय हरिं पुष्पम। सीमा सेटा उड़ी ଆସିବ ଜରିଟା ଛାଡ଼ି ଦେଇଦେଲି। हरे जो दावे पल पावे दुख विनसी मन का प्रभु दुख विनसी मन का सब सुखत समलावे सब खे में सुख लावे ज्योति में गरीबी। ओम जय जगदीश हरे। माता पिता तुम मेरे, शरण रहूं मैं किसकी, स्वामी शरण रहूं मैं किसकी, तुम बिन और ना दूजा, स्वामी बिन और ना दूजा, आस कर मैं किसकी। ओम जय जगदीश हरे। तुम पूर्ण परमात्मा, तुम अंतर्यामी प्रभु, तुम अंतर्यामी, परम ब्रह्म परमेश्वर, परम ब्रह्म परमेश्वर, तुम सबके स्वामी। ओम जय जगदीश हरे। तुम करुणा के सागर, तुम पालन करता स्वामी, तुम पालन करता, मैं मूरख कल जामी, मैं सेवक तुम स्वामी, कृपा करो भरता। ओम जय जगदीश हरे। तुम हो अगोचर, सबके प्राणपति स्वामी, सबके प्राणपति, तुम बिन और ना दूजा, स्वामी बिन और ना दूजा, आस कर मैं किसकी। ओम जय जगदीश हरे। दीना बंधु दुख हरता, ठाकुर तुम मेरे स्वामी, ठाकुर तुम मेरे, अपने हाथ।